आजच्या व्हिडिओमध्ये आपण मुद्गल पुराणोक्त गणेश न्यासहा अर्थात आपल्या असणाऱ्या विशिष्ट अवयवांच्या ठिकाणी श्री गणेशाची योजना श्री गणेश आचम्या प्राणायामं सङ्कल्पं च कृत्वा दक्षिणहस्ते वक्रतुण्डाय नमः वामहस्ते शुरुपकर्णाय नमः ओष्ठे विघ्नेशाय नमः अधरोष्ठे चिन्तामनये नमः सम्पुटे गजाननाय नमः दक्षिणपादे लम्बोदराय नमः वामपादेकदन्ताय नमः शिरसि एकदन्ताय नमः चिबुके ब्रह्मणस्पतये नमः दक्षिणनासिकायां विनायकाय नमः वामनासिकायां ज्येष्ठराजाय नमः दक्षिणनेत्रे विकटाय नमः वामनेत्रे कपिलाय नमः दक्षिणकर्णे धरणिधराय नमः वामकर्णे आशापूरकाय नमः नाभौ महोदराय नमः हृदये धूम्रकेतवे नमः दक्षिणबाहो स्वानन्दवासकाराय नमः वामबाहौ सच्चित्सुखधाम्ने नमः इति श्रीमुद्गलपुराणोक्त गणेश न्यास